श्री पञ्चमुखी हनुमान्मन्त्र ॐ नमो भगवते पञ्चवदनाय महाभीमपराक्रमाय सकलशत्रुसंहारणाय ॐ नमो भगवते पञ्चवदनाय महाबलप्रचण्डाय सकलब्रह्माण्डनायकाय सकलभूतप्रेतपिशाच शाकिनी डाकिनी यक्षिणीपूतना महामारीसकलविघ्ननिवारणाय स्वाहा आञ्जनेयाय विद्महे महाबलाय धीमहि तन्नो हनुमान् प्रचोदयात् ॐ नमो हनुमते महाबलप्रचण्डाय महाभीमपराक्रमाय सकलज्वरविद्वंसनाय स्वाहा ॐ नमो भगवते प्रकटपराक्रमाय गजक्रान्तदिग्मण्डलयशोवितान धवलीकृतमहाबलपराक्रमाय पञ्चवदनाय नरसिंहाय वज्रदेहाय ज्वलदग्नितनूरुहाय रुद्रावताराय महाभीमाय मम महा सिद्धिम् देहि देहि स्वाहा ॐ नमो भगवते पञ्चवदनाय महाभीमपराक्रमाय सकलसिद्धिदाय वाञ्छितपूरकाय सर्वविघ्ननिवारणाय मनोवाञ्चितपरप्रदाय सर्वजीवशीकराय दारिद्र्यविद्वांसनाय परममङ्गलाय सर्वदुःखनिवारणाय पञ्चनीपुत्राय सकलसम्पत्तिकराय जयप्रदाय ॐ ह्रीं श्रीं प्रां ह्रूं फट् स्वाहा इति पञ्चमुखी हनुमान्मन्त्रसम्पूर्णम्